ॐ प्रणमस्य शिरसा देवं गौरीपुत्र विनायकं भक्तवास स्मरे नित्यम् आयुकामार्थसिद्ध्यै प्रथमगं वक्रतुण्डस्य एकदन्तं द्वितीयकं तृतीयं कृष्णप्रियाक्षु गजव्यक्तं चतुर्थकं लम्बोदरं पञ्चमं हस्तविकट एष सप्तमं विघ्नराजं च धूम्रवर्ण तथाष्टमं नवमं भालचन्दं च दशमं तु विनायकं एकादशं गणपति द्वादशं तु गजाननं द्वादश तानि नामानि त्रिसन्ध्य पठेत् नर नास्ति विघ्न भयतस्य सर्वसिद्धि लभते ध्रुवं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् ॐ गां गणपतये नमः ॐ गां गणेशाय नमः ॐ गां गणेशाय नमः प्रणमस्य शिरसा देवं गौरीपुत्र विनायकं भक्तवास स्मरे नित्यम् आयुकामार्थसिद्ध्यै प्रथमं वक्रतुण्डस्य एकदन्तं द्वितीयकं तृतीयं कृष्णप्रियाक्षु गजव्यक्तं चतुर्थकं लम्बोदरं पञ्चमं हस्तमव विकट एव च सप्तमं विघ्नराजं च धूम्रवर्ण तथाष्टमं नवमं भैरवं पूक्तं नवमं भालचन्दं च दशमं तु विनायकं एकादश गणपति द्वादशं तु गजाननं द्वादश तानि नामानि त्रिसन्ध्य पठेत् नर नास्ति विघ्न भयतस्य सर्वसिद्धि लभते ध्रुवम् ॐ गां गणेशाय नमः ॐ गां गणेशाय नमः। এই গণেশৰ স্তোত্ৰম পাঠ কৰিলে মন বুদ্ধি ঠিক থাকে আৰু এই স্তব যিকোনো মুহূৰ্তত যিকোনো স্থানত পাঠ কৰিব পাৰে। বিশেষকৈ যদি আপোনাৰ দোকান বিক্ৰী হোৱা নাই বা আপোনাৰ যদি কোনো সমস্যাত পৰিছে বা আপুনি যদি যাত্ৰাৰ কালীনত এই বিঘ্নদাহক মন্ত্ৰটো যদি পাঠ কৰে তেতিয়া অনিবাৰ্যই ফল পাব। ধন্যবাদ।